ज्योतिषे ॐ श्रौं ब्रह्मशास्त्राय ॐ फट् स्वाहा। ब्रह्मीरत्मः विष्णुन्दरत्नं सर्वतोमुखं ब्रह्मीशरन्नद्यार्पतिर्नमाम्यं स्वाहा। ॐ सुदर्शनाय महाज्वालाय धीमहि प्रचोदयात् स्वाहा। सुदर्शनायनं श्रुत्वा नाम शब्दं श्रुतवत्करकं देवनक्रीडयेषु स्वर्गैः स्वयमद्योपायविवशन्या मन्ताक्षं यान्त्यमद्यं प्रद्योत्पकैः दर्शितोत्थानकर्पैः अक्षं सौदर्शनं प्रक्षेपे बोधां वीरमानान्तराय समुद्रासारं प्रसव परिगण पत्रपत्रोपमन्तं सम्यक् दोषादुदोषादुरकपर्षत्पीतक्तोदकासु अक्षं रक्षस्तरो नाम अशिरदर्शने प्राप्तमूर्तिमूर्ति साधस्तादिचितुर्वास्तविकदर्शने द्वेषिणां लोचनाय समुद्रासारं श्रीशां सङ्ग्रामसत्रे माधवगौरवादित्ये सम्पदामि जिह्वाले तत्रैक्वे तरुदुर्गविदुर्गोदरें जिह्वा वैकुण्ठानस्य कुण्डमानवसत्पिणिका वेदिमध्ये दिश्यादिगतिदेशं परिमगोदां नक्षत्रोमेशमक्षम् समुद्रासारं स्वाहा। दुरादिशुङ्गाधनुजविजयनाश्चरामद्यमानां चतुस्तम्भेनमानां शिरसि चतुर्दाचित्तमुस्तास्ति पुण्यै व्यक्तैरभ्यक्तमूर्ते विजल्गल्पे नित्यवियायि लब्धे अन्यच्छस्यानुबन्धं जले जगदां क्रीडितं।